सुवर्णस्य हिरण्यस्य जन्म सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवते। ओम हिरण्यपात्रं मधोः पूर्णं ददाते मधव्योसानेते एकधा ब्रह्मण उपहरते एकधैव यजमान आयुस्तेजो दधाते। हर नमः पार्वती पतये हर हर महादेव। ఓం అందరూ అవకాశం ఉన్నప్పుడు కూర్చోండి, ఏం పర్వాలేదు. తడిగా ఉన్న కూర్చుంటే వెనక వాళ్ళకి బాగా కనపడుతుంది. గాయత్రి ముందుకు రా. అమ్మ మళ్ళీ రాదు. ఇంతకంటే మహద్భాగ్యం స్వామి. నా ఒళ్ళు కూర్చోండి. ముందు వాళ్ళు కూడా కూర్చోండి. కూర్చుంటే వెనక వాళ్ళు కూర్చోండి. చాలా మంది కనబడుతుంది.
आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः विशतेरिव मातरः तस्मा अरङ्गमामभोजस्य क्षयाय जिन्वथा आपो जनयथा च नः आप्यायस्व समेतु ते विश्वतः सोमवृष्टियम् भवावाजस्य सङ्गथे आप्यायस्वमदिन्तम सोम विश्वाभिरोतिभिः भवानः सप्रथस्तमः सन्ते पयागुंसि समयन्तु वाजाः संवृष्णियान्यभिमातिशाः आप्यायमानो अमृताय सोमदिविश्रवागस्युत्तमानि धिष्वा सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व माम् भवोद्भवाय नमः दधिक्रावण्णो अकारसञ्जिष्णोरश्वस्य वाजनः सुरभिनो मुखाकरत्प्रण आयोगुं शतारिशत् वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूत मनोन्मनाय नमः शुक्रमसि ज्योतिरसि तेजोसि देवो वस्सवितोत्पुनः त्वच्छिद्रेण वसो सूर्यस्य रश्मिभिः अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्तेऽस्तु मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वेर्नः सन्त्वोषधीः मधुनक्तमतोषसि मधुमत्पार्थिवगुम्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तानः शिवाः शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगुं हिरण्यम् अद्भ्यः सम्भोतमृतम् प्रजासो तत्सम्भरन्नुत्तरतो निधाय अतिप्रयच्छन्दुरितिन्तरेयम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो याः फलिनेर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्वगुंहसः शम्भवे नमः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यमवतो दैशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः या दैशः शिवतमा शिवम् बभूवते धनुः शिवा सर्व्याया तवतया नो रुद्रमृडया या ते रुद्रशिवा तनोरघोरापापकाशिनी तयानस्तनुभाषन्तमया गिरिशन्ताभिजाकशेः यामिषम् गिरिशम् दहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताङ्गुरुमाहि गुंसेः पुरुषम् जगत् प्रथमो दैव्याभिषक अहेकस्य सर्वाञ्जम्भयन् सर्वास्ते असौ यस्ताम्रो अरुणौ तव भ्रस्व मङ्गलः हे जयमागुं रुद्राभितो दिक्षु श्रिताः सहस्रशो नीलग्रीवो विलोहितः उतयनम् गोपादृशन्नदृशन्नुदहार्यः उतयनम् विश्वाभूतानि सदृष्टा मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधोजयस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नयोर्ज्या याश्च ते हस्तैषवः पराता भगवो वप अवतत्यधनस्त्वगुम् सहस्राक्षशुधे शुधे विशेर्यहल्यानाम् मुखा शिवो नः सुमना भव विद्यम् धनः कपर्दिनो विशल्यो बाणवागुमुत अनेशन्नस्यैषवाभुरस्य निषङ्गतिः याते हेतुर्मेढुष्टमहस्ते बभूव तया अस्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते स्त्वायुधायानातताय दुष्टवे उभाभ्यामुत ते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो जयिषुतिस्तवारे अस्मन्निधे हितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्येषाञ्जपतये नमो नमः हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्पिञ्जराय पथीनाम् पतये नमो नमः बभ्लुषाय विव्याधिनेन्नानाम् पतये हरिकेशायोपवेतने पुष्टानाम् पतये नमो नमो भवस्य हेत्यै क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय पतये नमो नमो रोहिताय स्थपतये पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये
भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय पत्येनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिना व्याधिनेनां पतये ककुभाय शङ्गणे स्तेनानां पतये शङ्गणेषु धिमते तस्कराणां पतये नमो नमो वञ्चते स्थायूनां पतये नमो नमो निधैरवे परिधरायारण्यानां पतये सृगाविभ्यो जिघागुं सद्भ्यो मुष्टदां पतये नमो नमो सुमभ्यो प्रकृतानां पतये नमो नमः उष्णेषणे गिरिधराय पतये नमो नमः सुमद्भ्यो धन्वाविभ्यस्तवो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यस्तवो नमो नमः स्वपद्भ्यो वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च सभाभ्यः सभापतिभ्यस्तवो नमो नमः श्वेभ्यो नमः व्याधिनेभ्यो विविध्यन्तेभ्यस्तवो नमो नमः उगणाभ्यस्त्रिकुमतेभ्यश्च गृत्सेभ्यः गृत्सपतिभ्यस्तवो नमो नमः व्रातेभ्यो वो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो वो नमो नमो महद्भ्यः क्षुल्लकेभ्यस्तवो नमो नमो वो नमो नमः सेनाभ्यः सेनानिभ्यस्तवो नमो नमः सङ्ग्रहेतृभ्यस्तवो नमो नमस्तक्षभ्यो वो नमो नमः कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमः पुञ्जुष्टेभ्यो वो नमो नमः सुकृद्भ्यो धन्वकृद्भ्यश्च मृगयुभ्यश्वनेभ्यस्तवो नमो नमः स्वभ्यः स्वपतिभ्यस्तवो नमः नमो भवाय रुद्राय नमः सर्वाय पशुपतये नमो श्रुतिकण्ठाय नमः कवर्तिने जव्युक्तकेशाय नमः सहस्राक्षाय नमो गिरिशाय विष्टाय नमो मेढुष्टमाय नमो ह्रस्वाय वामनाय नमो बृहते नमो वृद्धाय संवृद्धने नमो अग्रयाय नमः आसवेदाजराय नमः शीघ्रयाय नमः और्म्याय वस्वन्याय नमः स्रोतस्याय नद्येभ्याय नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय चापकल्भाय नमो जघन्याय बुद्ध्याय नमः सौभ्याय नमो याम्याय क्षेम्याय नमो उर्वर्याय जघल्याय नमः श्लोक्याय नमो वन्याय कक्ष्याय नमः श्रवाय नमो नन्दभ्याय हनन्याय नमो धृष्टमे च प्रभुषाय नमो दूताय नमो निषङ्गणे च शुधमते नमस्तेक्ष्णे शवे नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च सरस्याय नमः कोप्याय च वट्याय च नमः नमो मेघ्याय च विद्युत्याय च नमः ऐध्र्याय च तप्याय च नमो वात्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमो शिवा विश्वा भेषजेतया नो मृडदेवसे इमाकं रुद्राय तपसे कवर्तिने क्षेत्वेराय यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृति क्षेत्वेराय यच्छञ्जयोस्य मनुराय जय पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानोर्भगं मानौक्षन्तमुतमानौक्षितं मनोवधेः पितरं मोदमातरं प्रियामानस्तनवो रुद्ररेरिषा वीरान्मानो रुद्रभामितो वधेरः विष्णुन्तो आरात्ते गोघ्नौदपूर्वसघ्ने रक्षाजनो दिशदेव प्रोक्षधातन शर्मयच्छद्विवरः तर्हि श्रुतं कर्तसतं युवानं मृगन्न भेममुपहत्तमुग्रं रुद्रचरित्रे रुद्रस्तवानो अन्यन्तेऽस्मिन्निव बन्धो परिणो रुद्रस्य हेतृवर्णक्वरित्वे हस्य दुर्मधुरघायोः नमस्थिरामघवद्भ्यस्तनश्वमेढ्वस्तोकाय तनयाय मृडय मेढुष्टमशिवतम शिवो नः सुमना भव परमे वृक्षाय धन्निधाय कृत्यं वसानहाजरविनाकं बिभ्रदागे विकिरदविरोहित नमस्ते यास्ते सहस्रगुण सामीशानो भगवः पराचीनां खाग्रे सहस्राणि सहस्रयोजय रुद्राधिभूम्याम् एषाकं सहस्रयोजने धन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवाधि नीलग्रीवाश्रितकण्ठाः सर्वाः नीलग्रीवाश्रितकण्ठादिवकुं रुद्रा उपश्रिताः हे वृक्षेषु अस्मिञ्जरा नीलग्रीवा विलोहिताः हे भूतानामधिपतयोऽभिषिखाः सहस्रवर्तिनः हे अन्येषु विविध्यन्ति पात्रेषु भूतोजनान् हे पथाम्बधरक्षयैलवृतायुधाः एतावन्तस्य भोजागुंसस्य दिशो रुद्राविदस्थिरे येषागुं सहस्रयोजने मधन्वानि तन्मसे नमो रुद्रेभ्यो जय पृथिव्याये अन्तरिक्षे तेभ्यो दश प्राचेर्दश दक्षिणादश प्रदेशेर्दशोदेशेर्दशोर्ध्वास्तेभ्यो तेयन् विस्मयस्य नोद्वेष्टितं वोजं भे दधामि
त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षे यमामृतात् यो रुद्रो अग्नौ यो अप्सयो सदेश यो रुद्रो विश्वाभुवना विवेश तमुष्टो हेयस्विः सुधन्वा यो विश्वस्य क्षेत्रभेषस्य यक्ष्वामहे सौमनसाय रुद्रन्नमो भृत्येवंसनन्दवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजायं शिवाभिवर्षणः एते सहस्रमहितं वासा मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्रो सदा शिवो संचमे मयस्तमे प्रियंचमे नुकामस्तमे कामस्तमे सौमनसस्तमे श्रेयस्तमे वस्यस्तमे यशस्तमे भगस्तमे द्रविणन्तमे भर्ताचमे क्षेमस्तमे धृतस्तमे विश्वंचमे महस्तमे सोस्तमे प्रसोस्तमे सीरंचमे लयस्तमर्तंचमे अमृतंचमे सुशाचमे सुदनंचमे इडा देवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्थामदाने देवासोक्तवाजः पृथिवीमातर्मामाहिगुंसेर्मधुमनुष्य मधुमदिष्यामि मधुमतें देवेभ्यो वाचमुद्यासकुम् मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरो न वदन्तु ॐ शान्तिः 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 नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय पतये अंबिका पतये उमापतये पशुपतये नमो नमः हर हर महादेव ओम पूर्णं ददाति मधव्योसानेते एकधा ब्रह्मण उपहरति एकधैव यजमान आयुस्तेजो हिरण्यसन्द्रुगपान्नपात्सेदो हिरण्यवर्णः हिरण्यात्पर्योने विशुद्ध्या మంచివి అవి మంచివి ఇవన్నీ వాడాల్సింది శర్మగారు ఈ పూలు ఇవ్వండి అక్కడ దాని మీద పెట్టండి शिवाय नमः महेश्वराय नमः संभवे नमः पिनाकिने नमः शशिशेखराय नमः विरूपाक्षाय नमः कपर्तिने नमः नीललोहिताय नमः शंकराय नमः शूलपाणये खट्वांगिने नमः विष्णुवल्लभाय नमः शिवविष्टाय नमः श्रीकंठाय नमः भक्तवत्सलाय नमः भवाय नमः सर्वाय नमः त्रिलोकेशाय नमः शिवाप्रियाय नमः उग्राय नमः कपालिने नमः कामारये नमः अंधकासुरसूदन गंगाधराय नमः ललाटाक्षाय नमः कालकालाय नमः भीमाय नमः प्रशोहस्ताय नमः मृगपाणये नमः जटाधराय नमः कवचिने नमः कठोराय नमः त्रिपुरांतकाय नमः वृषांकाय नमः वृषभारूढाय नमः सामप्रियाय नमः सर्वयाय नमः त्रयीमूर्तये नमः अनीश्वराय नमः सर्वज्ञाय नमः सोमसूर्याग्निलोचनाय नमः अभिषे नमः यज्ञमयाय नमः सोमाय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणनाथाय नमः हिरण्यरेतसे नमः दुर्धर्षाय नमः गिरीशाय नमः अनघाय नमः भुजंगभूषणाय नमः भर्गाय नमः गिरिधन्वने नमः कृत्तिवाससे नमः पुराराथये नमः भगवते नमः प्रमथाधिपाय नमः सूक्ष्मतनवे नमः जगद्व्यापिने नमः जगद्गुरवे नमः व्योमकेशाय नमः महासेन चारुविक्रमाय नमः रुद्राय नमः भूतपतये नमः स्थानवे नमः दिगंबराय नमः अष्टमूर्तये नमः अनेकात्मने नमः सात्विकाय नमः शाश्वताय नमः खंडपरशवे नमः अजाय नमः पाशविमोचकाय नमः पशुपतये नमः देवाय नमः महादेवाय नमः व्ययाय नमः हरये पूषदन्तविदे नमः व्यग्राय नमः दक्षाध्वरहराय नमः
भगनेत्रभिधे नमः व्यक्ताय नमः सहस्राक्षाय नमः अपवर्गप्रदाय नमः अनंताय नमः तारकाय नमः परमेश्वराय नमः। ओम त्र्यंबकं यजामः इत्याह मृत्योर्मुक्षे यमामृतादितिवा वै तदाह उत्किरन्ते भगस्य लेप्सन्ते मोते कृत्वा सजन्ते यथा जनयते वसंकरोते तादृगेव तत् एष ते रुद्रभाग इत्याह निरवत्यै अप्रतेक्षमायन्ते अपः परिषिञ्चते रुद्रस्यान्तर्हित्यै प्रवाहेतेऽस्माल्लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ते आदित्यं चरुं पुनरेत्य निर्वपते इयं वा अदितिः अस्यामेव प्रतिष्ठन्ते सोमो वा एतस्य राज्यमादत्ते यो राजा सन्राज्यो वा सोमेन देवसुवामेतानि हवेगुंसि भवन्ति एतावन्तो वै देवानागुंसवाः स एवास्मै सवान् प्रयच्छन्ति देवसो राजा भवति बहुग्वै बह्वजा विकायै बहुव्रीह्यवायै बहुमासतिलायै बहुहिरण्यायै बहुहस्तिकायै बहुदासपूरुषायै रयिमत्यै बहुरायस्पोषायै राजास्तु पूर्णा पश्चादुत पूर्णा पुरस्तात् उन्मध्यतः पौर्णमासे तस्यां देवा अधिसंवसन्तः उत्तमेनाथ इह
వాద్యం అన్యేష్ట్యాజతే ఇమాన్ జనతాకం సంగృహ్ణానేతే పాదశారత్నేన సదాభవతే ఆదశమాసా సంవత్సరః సంవత్సరమేవావరుణ్ణే మౌంజే భవతే ఊర్వై ముంజాః ఊర్జవేవావరుణ్ణే చత్రా నక్షత్రం భవతే చిత్రం వా ఏతత్ కర్మ యదస్వభేదస్వవృద్ధై పూర్ణపాత్రమానజతి దేవాస్యాం ప్రజాన్ దధాతి ప్రజయా హిమదుష్ట పూర్ణః ముఖం వివృష్టే అవభృతస్యైవ రూపం కృత్వా తిష్ఠతి.
जाया पद्मोद्भवस्य प्रणतजनततेः सर्वमिष्टं दिशन्ति इन्द्रोपेन्द्रादिवन्द्या त्रिभुवनजननी वाक्सवित्री शरण्या सेयं श्री शारदाम्बा सकलसुखकरी मङ्गलानि प्रदद्यात् सेयं श्री शारदाम्बा सकलसुखकरी मङ्गलानि प्रदद्यात् श्री शारदाम्बां भजे श्री शारदाम्बां भजे श्रुतकल्पवल्लीं श्री शारदाम्बां भजे श्रुतकल्पवल्लीं कारुण्यवारानिधिं कलिकल्मषघ्नीं श्री शारदाम्बां भजे श्रुतकल्पवल्लीं कारुण्यवारानिधिं कलिकल्मषघ्नीं श्री शारदाम्बां भजे श्रुतकल्पवल्लीं कारुण्यवारानिधिं कलिकल्मषघ्नीं श्री शारदाम्बां आपो जनजथा जनः आप्याजस्व समेतते विश्वरस्व ववृष्टिजम् भवावाजस्य सङ्गते आप्याजस्व परिन्दमसो भविष्याविरोधिमे भवानस्य प्रणस्तमः सन्ते पजागम् ददमजन्दुवाजाः संवृष्टिजान्यभिमातिशः आप्याजमानो अवृणाजसो परिविष्टवागस्यद्दमातिधश्च पकारशन्निष्ठोरुष्यस्य वादिनः सुरविलोमगागरत्प्रणाजोगन्धरारुषण पञ्चकृष्टे सूर्यैव ज्योतिषावस्तदान सहस्रदाश्चतसा वाज्जर्वा प्रणक्त्वबद्धा समिवावचाकुंसि ज्योतिरसने ज्योतिरेवो वस्तविदात्मनात्मच्छिद्रेण वसो सूर्यस्य रश्मिभिः सरदा जते वधुक्षरन्ति दन्दवा माध्वेर्न सन्दोदधे मधुनक्तपदोषजपदपत्पार्थिवकं मधुद्योरस्तुरः पिरा मधुवान्नो वनस्पतिर्मधुमाकं वस्तु सूर्यः माध्वेर्गावो भवन्तु नः तानः शिवाः शर्कराः सन्तु अग्नेतश्चन्द्रगम्भरण्यम् अध्यसम्मोदमृडम् प्रजासो तत्सम्मरन्नुत्तरडो दधाय अतिप्रजच्छन्दरुनिन्दरेयम्
या फलनेर्या फला पुष्पा बृहस्पति प्रसूतास्तानो मञ्जन्दकम्भसः सुरवावसोमराते यतोरिदः दिवेदः सनः परशरति दुर्गाणि विश्वानावे वसन्सुन्दरणात्यग्निः तामग्निवर्णान्तपसाच्चलन्दें वैरोचनीं सुदुष्टा दुर्गान् देवीकुं शरणमहं प्रपद्ये सुदरसदरसे नमः अग्ने त्वं वारजानव्योऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा भूस्त्रत्वेव कुलान उर्वे विश्वानिदा दुर्गः जानवेदस्तन्नन्नदावादरणादिपरुषे अग्ने त्रिवन्मनदागृणानोऽस्माकं बोद्धविदातनूनाम् प्रणदादितकं दामानवक्त्रभक्तिकं भवेव परमात्सरस्तात् सरपरशरति दुर्गाणि विश्वाम् अनुसृणात्यग्निः प्रत्तोषकमेड्याद्धरेदराज्यहोदानव्यश्चरत्से स्वाञ्जाग्ने धर्मं विप्रजस्वात्मभ्यन्नतोपकमाजनस्व गोभिर्दुष्टमजनोदिशक्तन् प्रविष्टोरुसन्दरेम नागस्य विष्टमविदं वदानो वैष्णवे लोकैषमानजन्दा कात्याजनाय विद्महे कन्याकुमारधीमहे तन्नो दुर्गिः प्रचोदयात् हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मये लक्ष्मीं जातवेदो महावः तां महावह जातवेदो लक्ष्मीवदवगामिनीं यस्यां हिरण्यं विन्दे जङ्गावश्यं पुरुषादहम् अश्वमोर्वा प्रणबद्धाम् सृजन् देवीव वक्मजे श्रीर्मा देवी दुषदां कान्दोत्पिरां हिरण्यप्राकारामार्ताम् तृप्तां तर्पयन्ति पद्मे स्थिरां पद्मवर्णां दाविगोवक्मजे श्रियं चन्द्रां प्रभादां यदुदाज्ज्वलन्तीं भोगे देवदुष्टावदानां तां पद्मदेवीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तां वृणे आदित्यवर्णेन पदोधिरामो तस्य फलानि तपसानन्दमाजान्दराजाष्टबाह्या लक्ष्मीः उपैतुमान्नेव जगत्कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् क्षुत्पिपासावनाञ्जेष्ठावलक्ष्मीर्नाशजाम्यहम् अभूतिपदवृद्धम् च सर्वान् निर्णुतमेकहात् गन्धद्वारान् नित्यपुष्टाङ्गरेषिणीम् ईश्वरीम् सर्वभूतानां दामिको वक्मजे श्रियम् मनसः काममाकूतिम् मातः सत्यवसेवसे पशूनां रोममन्दस्य वजश्रेष्ठ जनायशः कर्तवेन प्रजाभूता श्रियं वासज मे कुले मातरं बद्धमालिने आपस्रणन्तस्निग्धानिजग्नेन वदमे गृहे निजदेवीं मातरं श्रियं वासज मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णाम् सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो भावः आर्द्रां यक्करणे यष्टिं पिङ्गलां बद्धमालिने चन्द्रां हिरण्मयीं लक्ष्मीं तां मावहदातवेदो लक्ष्मीवदवगामिने यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देदं पुरुषादहं महादेव्यै विद्महे विष्णुपत्यै धीमहि तन्नो लक्ष्मी प्रचोदयात् वाजेभिर्वाजनेवते हे राम विद्यवतो आनो देवो बृहदपर्वताना सरस्वती रदागन्धुजज्ञम् हवन्देवेदुषाणा घटाति शक्वाल्लो वाचपशते शृणोतु दुष्टो वाचो भोजा सन्तुष्टो वाचस्परजे देवि वाक् यद्वाचो मधुभक्तस्मिन्नाधाः स्वाहा सरस्वत्यै प्रजास्तोमकम् बृहज्जाजत्रवर्तने तिस्रो देवेर्परिहिरेदकं सदन्विडा सरस्वती भारती महे गृणाना चोदचित्रे सोनदाडाञ्चेदन्ते सुमतीनां यज्ञन्दधे सरस्वती पावीरवे कन्या चित्राजस्सरस्वती वीरभत्ते धिजह्नात् नाभिरक्षद्रकं नरणकं दजोषादुराधरसङ्गृणते शर्मजकं सत् आदित्यैर्नो भारतीवष्टजर्जकम् विडो बहुतावदभिस्तजोषा जज्ञन्नो देवीरव्रतेषु पावमानीर्यो अध्येते पृथिभिः सम्मृडकम् रसम् तस्मै सरस्वती दुहे क्षीरकम् दर्भिर्मधोदकम् पावकादः सरस्वती वाजेभिर्वाजिनेवते यज्ञम् वष्टुधिजावसुः सरस्वत्यभिरोले शिवस्यः मामस्मरेः पदसामानाधक ऋषस्तरः सख्या वेश्या च
महात्वत्क्षेत्राण्यरणानि कन्मा उतरः प्रजा प्रजासु सप्तस्तदातु दुष्ट सरस्वती स्तोम्याभूत् इमाजुक्वानादुष्पदा नमोभिः प्रतिस्तोमकं दरस्वति जुषस्व तव शर्मन् प्रजत वेदधानाः उपस्थेजाम शरणन्न वृक्षं देवीं वाचपचरजन्द देवाः सा नो वन्दे शवोर्जन्दुहाना धेनुर्वाकस्मानुपदुष्टनयितो यद्वाक्वदन्त्यविदेतनानि राष्ट्रे देवानान् शसानवन्दा वस्तिरस्याः परमन्दकामा गौरी विभाजसलिराज दक्षते एकपदे द्विपदे साचतुष्पदे अष्टापदे नवपदे बभूवुषे सहस्राक्षरा परमे व्योमन् तस्याकं सुपर्णा अधिविक्षरन्ते तेन देवन्ति प्रतिषष्टलस्तः ततः अक्षरत्यक्षरम् तद्दृष्टभवदेवते जुषदामेवाकिरकं भविः विराट् देवी पुरोहिता हव्यमाणनपाजने यया रूपाणि बहुधा वदन्ति सा नो विराडनपस्फुरन्ते वाग्देवी तुषदामिदकं भविः प्रते भगे सरस्वती सुभगे वाजदेवते सत्यवादे भरे पतिम् इदन्ते हव्यं गणवत्सरस्वते सत्यवादे प्रभरे माम् इमानि ते दुरिता सौभगानि तेभिर्वजगं सुभगासस्याम यदप्सुते सरस्वती मोष्टस्य सुजन्मधो या सरस्वती वेदं भल्या तस्यां मेरास्व तस्यास्ते भक्षीय तस्यास्ते भूष्टभाजो भोजास्व अंगान्यात्मन्भिषदादरश्चिना आत्मानमङ्गैः सपधात् सरस्वती इन्द्रस्य रूपकं शतमानमाजुः चन्द्रेण ज्योतिरमृतन्दधाना समिद्धो अग्निरश्चिना तप्तो घर्मो विराट् सुदः दुहे धेनुः सरस्वती सोमकं शुक्लभिहेन्द्रियं कवश्चानव्यजस्वते अश्विभ्यान्नदरोदिशः इन्द्रो नरोदसे दुःखे दुहे कामान् सरस्वते ऋतुथेन्द्रो वनस्पतिः शशमानः परिस्रुता दुहे धेनुः सरस्वते इयगं शुष्पेभिर्भिसखा इवारुजत सानुगिरीणाम् पारावदग्धे भवसेतु भक्तिभिः सरस्वते मामिवादेव धेतिभिः यस्यान्देवादसर्भोजनानि एकाक्षरान् द्विपदाकं षट्पदान् च वाचन् देवावदेवन्त विश्वे वाचं गन्धर्वा पदवो मनुष्याः वाचे वा विश्वा भवनान्यर्पिता सा नोऽहमन्तु सदामिन्द्रपत्ने वेदानां माता मृडस्य नाभे सा नो दुषाणोपजग्यमागात् अवन्ति देवी स्वहवामे अस्तु या वृषजो मन्त्रकृतोपदेशिणः तान् देवीं वाचकं भविषा जदापहे सा नो दधातु सुकृतस्य लोके चत्वारि वाक्परिमिता पदानि गुहात्रीणि दिशानेऽङ्गजन्ते तुरीयं वाचो मनुष्या वदन्ति आलो यज्ञं भारते तूजमेतो इडा मनुष्यधिगते रजन्ति तिस्रो देवीर्बर्हिरेदग्रस्योनं सरस्वती स्तपसत्तनन्दो रटेरद्या वा पृथिवी रटेरत्तकं सरस्वती कृतान्नः वाक्येन सोऽयत्किञ्चाननमो दिव यस्ते स्तनश्च जगोजोपजो भूः येन विश्वापुष्यशिवार्याणि यो रत्तथा वसुविद्यः सुरत्वः सरस्वती न विहधातवेकः
सुवक्षोजकुम्भां सुधापूर्णकुम्भां प्रसादावलम्बां प्रपुण्यावलम्बाम् सुवक्षोजकुम्भां सुधापूर्णकुम्भां प्रसादावलम्बां प्रपुण्यावलम्बाम् सदा सेन्दुबिम्बां सदा नोष्टबिम्बां भजे शारदां वामजस्रं मदम्बाम् सदा सेन्दुबिम्बां सदा नोष्टबिम्बां भजे शारदां वामजस्रं मदम्बाम् कटाक्षे दयार्द्रां करे ज्ञानमुद्रां कलाभिर्विनिद्रां कलापै सुभद्रां कटाक्षे दयार्द्रां करे ज्ञानमुद्रां कलाभिर्विनिद्रां कला वीक्षणाजै नमः कर्पूरवीटे सौरभ्यकल्लोलित ककुप्तटाजै नमः कलिदोषहराजै नमः कंजलोचनाजै नमः कम्रविग्रहाजै नमः कर्मादिसाक्षिण्यै नमः कारयित्र्यै नमः कर्मफलप्रदाजै नमः एकाररूपाजै नमः एकाक्षर्यै नमः एकानेकाक्षराकृत्यै नमः एतत्तदित्यनिर्देश्याजै नमः एकानन्दचिताकृत्यै नमः एवमित्यागमाबोध्याजै नमः एकभक्तिमदर्चिताजै नमः एकाग्रचित्तनिर्ध्याताजै नमः एषणारहितादृताजै नमः एलासुगन्धिचकुराजै नमः एनःकूटविनाशिन्यै नमः एकभोगाजै नमः एकरसाजै नमः एकैश्वर्यप्रदायिन्यै नमः एकातपत्रसाम्राज्यप्रदायै नमः एकान्तपूजिताजै नमः यजमानप्रभाजै नमः एजतनेकजगदीश्वर्यै नमः एकवीरादिसंसेव्याजै नमः एकप्राभवशालिन्यै नमः ईकाररूपाजै नमः ईशत्र्यै नमः ईप्सितार्थप्रदायिन्यै नमः ईदृगत्यविनिर्देश्याजै नमः ईश्वरत्वविधायिन्यै नमः ईशानादिब्रह्ममज्यै नमः ईशित्वाद्यष्टसिद्धिदाजै नमः ईक्षत्र्यै नमः ईक्षणसृष्टाण्डकोट्यै नमः ईश्वरवल्लभाजै नमः ईडिताजै नमः ईश्वरार्धाङ्गशरीराजै नमः ईशाधिदेवताजै नमः ईश्वरप्रेरणकर्जै नमः ईशताण्डवसाक्षिण्यै नमः ईश्वरोत्सङ्गनिलयाजै नमः ईतिबाधाविनाशिन्यै नमः ईहाविरहिताजै नमः ईशशक्त्यै नमः ईशत्स्मिताननाजै नमः लकाररूपाजै नमः ललिताजै नमः लक्ष्मीवाणी निषेविताजै नमः लाखिन्यै नमः ललनारूपाजै नमः लसद्दाटिमपाटलाजै नमः ललन्तिकारसत्फालाजै नमः ललाटनयनार्चिताजै नमः लक्षणोज्ज्वलदिव्याङ्गै नमः लक्ष्यकोट्यण्डनायिकाजै नमः लक्ष्यार्थाजै नमः लक्षणागम्याजै नमः लब्धकामाजै नमः लतातनवे नमः ललामराजदलिकाजै नमः लम्बिमुक्तालताञ्चिताजै नमः लम्बोदरप्रस्वे नमः लभ्याजै नमः लज्जाढ्याजै नमः लयवर्जिताजै नमः ह्रीङ्काररूपाजै नमः ह्रीङ्कारनिलयाजै नमः ह्रींपदप्रियाजै नमः ह्रीङ्कारबीजाजै नमः ह्रीङ्कारमन्त्राजै नमः ह्रीङ्कारलक्षणाजै नमः ह्रीङ्कारजपसुप्रीताजै नमः ह्रींमत्यै नमः ह्रीं विभूषणाजै नमः ह्रीं शैलाजै नमः ह्रीं पदाराध्याजै नमः ह्रीं गर्भाजै नमः ह्रीं पदाभिधाजै नमः ह्रीङ्कारवाच्याजै नमः ह्रीङ्कारपूज्याजै नमः ह्रीङ्कारपीठिकाजै नमः ह्रीङ्कारवेद्याजै नमः ह्रीङ्कारचिन्त्याजै नमः ह्रीं नमः ह्रीं शरीरण्यै नमः हकाररूपाजै नमः हलधृक्पूजिताजै नमः हरिणेक्षणाजै नमः हरप्रियाजै नमः हराराध्याजै नमः हरिब्रह्मेन्द्रवन्दिताजै नमः हजारूढासेविताङ्घ्रियै नमः हयमेधसमर्चिताजै नमः हर्यक्षवाहनाजै नमः हंसवाहनाजै नमः हतदानवाजै नमः हत्यादिपापशमन्यै नमः हरिदश्वादिसेविताजै नमः हस्तिकुम्भोत्तुङ्गकुचाजै नमः हस्तिकृत्यप्रियाङ्गनाजै नमः हरिद्राकुङ्कुमादिग्धाजै नमः हर्यश्वाद्यमरार्चिताजै नमः हरिकेशसख्यै नमः हादिविद्याजै नमः हालामदालसाजै नमः सकाररूपाजै नमः सर्वज्ञाजै नमः सर्वेश्यै नमः सर्वमङ्गलाजै नमः सर्वकर्तृजै नमः सर्वभर्तृजै नमः सर्वहन्त्रिजै नमः सनातन्यै नमः सर्वानवद्याजै नमः सर्वाङ्गसुन्दर्यै नमः सर्वसाक्षिण्यै नमः सर्वात्मिकाजै नमः सर्वसौख्यदात्रिजै नमः
సర్వవిమోహిన్యై నమః సర్వాధారాజై నమః సర్వగతాజై నమః సర్వావగుణవర్జితాజై నమః సర్వారుణాజై నమః సర్వమాత్రే నమః సర్వభూషణభూషితాజై నమః కకారార్థాజై నమః కాళహంత్రిజై నమః కామేశ్యై నమః కామితార్థదాజై నమః కామసంజీవిన్యై నమః కళ్యాజై నమః కఠినస్తనమండలాజై నమః కరభౌరవే నమః కళానాథముఖ్యై నమః కచజితాంబుధాజై నమః కటాక్షస్యందికరుణాజై నమః కపాలి ప్రాణనాయికాజై నమః కారుణ్య విగ్రహాజై నమః కాంతాజై నమః కాంతిధూతజపావల్యై నమః కళాలాపాజై నమః కంబుకంఠ్యై నమః కరనిర్జిత పల్లవాజై నమః కల్పవల్నే సమభుజాజై నమః కస్తూరి తిలకాంచితాజై నమః హకారార్థాజై నమః హంసగత్యై నమః హాటకాభరణోజ్వలాజై నమః హారహారి కుచాభోగాజై నమః హాకిన్యై నమః హల్యవర్జితాజై నమః హరిత్పతి సమారాధ్యాజై నమః హఠాత్కార హతాసురాజై నమః హర్షప్రదాజై నమః హవిర్భోక్త్రిజై నమః హార్దసంతమసాపహాజై నమః హల్లీసలాస్య సంతుష్టాజై నమః హంసమంత్రార్థరూపిణ్యై నమః హానోపాదాన నిర్ముక్తాజై నమః హర్షణ్యై నమః హరిసోదర్యై నమః హాహాహూహూంఖస్తుత్యాజై నమః హానివృద్ధి వివర్జితాజై నమః హయ్యంగవీన హృదయాజై నమః హరిగోపారుణాం శుకాజై నమః లకారాఖ్యాజై నమః లతాపూజ్యాజై నమః లయస్థిత్యుద్భవేశ్వర్యై నమః లాస్యదర్శన సంతుష్టాజై నమః లాభాలాభ వివర్జితాజై నమః లంఘేతరాజ్ఞాజై నమః లావణ్యశాలిన్యై నమః లఘుసిద్ధిదాజై నమః లాక్షారస సవర్ణాభాజై నమః లక్ష్మణాగ్రజ పూజితాజై నమః లభ్యేతరాజై నమః లబ్ధభక్తి సులభాజై నమః లాంగలాయుధాజై నమః లగ్నచామరహస్త శ్రీ శారదా పరివేజితాజై నమః లజ్జాపద స్మారాధ్యాజై నమః లంపటాజై నమః లకులేశ్వర్యై నమః లబ్ధమానాజై నమః లబ్ధరసాజై నమః లబ్ధసంపత్ సమున్నత్యై నమః హ్రీంకారిణ్యై నమః హ్రీంకారాధ్యాజై నమః హ్రీం మధ్యాజై నమః హ్రీం శిఖామణజై నమః హ్రీంకార కుండాగ్నిశిఖాజై నమః హ్రీంకార శశిచంద్రికాజై నమః హ్రీంకార భాస్కరరుచ్యై నమః హ్రీంకారాంబోధంజలాజై నమః హ్రీంకార కందాంకురికాజై నమః హ్రీంకారైకప్రాయణాజై నమః హ్రీంకార దీర్ఘికా హంస్యై నమః హ్రీంకారోద్యానకైకన్యై నమః హ్రీంకారారణ్యహరణ్యై నమః హ్రీంకారాబాలవల్లర్యై నమః హ్రీంకార పంజరశుక్యై నమః హ్రీంకారాంగణదీపికాజై నమః హ్రీంకార కందరాసింహై నమః హ్రీంకారాంభోజబృంహికాజై నమః హ్రీంకార సమనోమాధ్యై నమః హ్రీంకార ధర్మంజర్యై నమః సకారాఖ్యాజై నమః సమరసాజై నమః సకలాగమ సంస్థుతాజై నమః సర్వవేదాంత తాత్పర్య భూమ్యై నమః సదస్లాశ్రయాజై నమః సకలాజై నమః సచ్చిదానందాజై నమః సాధ్యాజై నమః సద్గతిదాయిన్యై నమః సనకాదిమనిధ్యాయాజై నమః సదాశివకుటుంబిన్యై నమః సకలాధిష్టాన రూపాజై నమః సత్యరూపాజై నమః సమాహృత్యై నమః సర్వప్రపంచ నిర్మాత్రిజై నమః సమానాధికవర్జితాజై నమః సర్వోత్తుంగాజై నమః సంగహీనాజై నమః సద్గుణాజై నమః సకలేష్టదాజై నమః కకారుణ్యై నమః కావ్యలోలాజై నమః కామేశ్వర మనోహరాజై నమః కామేశ్వర ప్రాణాఢ్యై నమః కామేశ్వరోత్సంగవాసిన్యై నమః కామేశ్వర ఆలింగితాంగై నమః కామేశ్వర సుఖప్రదాజై నమః కామేశ్వర ప్రణయిన్యై నమః కామేశ్వర విలాసిన్యై నమః కామేశ్వర తపస్సిద్ధ్యై నమః కామేశ్వర మనఃప్రియాజై నమః కామేశ్వర ప్రాణనాథాజై నమః కామేశ్వర విమోహిన్యై నమః కామేశ్వర బ్రహ్మ విద్యాజై నమః కామేశ్వర గృహేశ్వర్యై నమః కామేశ్వర ఆహ్లాదకర్యై నమః కామేశ్వర మహేశ్వర్యై నమః కామేశ్వర్యై నమః కామకోటినిలయాజై నమః కాంక్షితార్థదాజై నమః లకారుణ్యై నమః లబ్ధరూపాజై నమః లబ్ధధియై నమః లబ్ధవాంఛితాజై నమః లబ్ధపాపమనోదూరాజై నమః లబ్ధాంకార దుర్గమాజై నమః లబ్ధశక్త్యై నమః లబ్ధదేహాజై నమః లబ్ధైశ్వర్య సమన్నత్యై నమః లబ్ధవృద్ధయై నమః లబ్ధలీలాజై నమః లబ్ధయౌవనశాలిన్యై నమః లబ్ధాతిశయ సర్వాంగ సౌందర్యాజై నమః లబ్ధవిభ్రమాజై నమః లబ్ధరాగాజై నమః లబ్ధపతయై నమః లబ్ధనానాగమస్థిత్యై నమః లబ్ధమోకాజై నమః లబ్ధసుఖాజై నమః లబ్ధహర్షాభిపూరితాజై నమః హ్రీంకారమూర్తయై నమః హ్రీంకార సౌధశృంగకపోతికాజై నమః హ్రీంకార దుగ్ధాభ్యసుధాజై నమః హ్రీంకార కమలేందిరాజై నమః హ్రీంకార మణిదీపార్చై నమః హ్రీంకార దురుశారికాజై నమః హ్రీంకార పేటకమణయై నమః హ్రీంకారాదృశమితాజై నమః హ్రీంకార కోశాశలతాజై నమః హ్రీంకారాస్థాన నర్తక్యై నమః హ్రీంకార శుక్తికా ముక్తామణజై నమః హ్రీంకార బోధితాజై నమః హ్రీంకారమయ సౌవర్ణ స్తంభ విద్రుమపుత్రికాజై నమః హ్రీంకార వేదోపనిషదే నమః హ్రీంకారాధ్వర దక్షిణాజై నమః హ్రీంకార నందనారామ నవకల్పక వల్లర్యై నమః హ్రీంకార హిమోద్గంగాజై నమః హ్రీంకారార్ణవ కౌస్తుభాజై నమః హ్రీంకార మంత్ర సర్వస్వాజై నమః ఓం హ్రీంకార పర సౌఖ్యదాజై నమః. భజంత్రి మేడం ಅಲ್ಲ ಹಚ್ಚಿಕೊಡು ಅಥವಾ ದೀಪ ಅದನ್ನು ಒಳಗೆ ಕೊಟ್ಬಿಡು.
यद्गानलोलां स्वभक्तैकपालां यशश्रीकपोलां हरे त्वक्षमालां कनत्रतलोलां भजे शारदां वामजस्रं मदम्बां करे त्वक्षमालां कणत्प्रतलोलां भजे शारदां वामजस्रं मदम्बां सुसीमन्तवेणीं दृशानिर्जितैणीं रमत्तीरवाणीं स्तुतां तापसैसर्गपूर्वस्थितां भजे शरदां वामजस्रं मदम्बां कुरङ्गे पुरङ्गे मृगेन्द्रे खगेन्द्रे मराले मदेभे महोक्षेधिरूढा कुरङ्गे तुरङ्गे मृगेन्द्रे खगेन्द्रे मराले मदेभे महोक्षेधिरूढा महत्यां नवम्यां सदा सावरूपा भजे शारदां वामजस्रं मदम्बा महत्यां नवम्यां सदा सावरूपा भजे शारदां वामजस्रं मदम्बा ज्वलत्कान्तिवह्नीं जगन्मोहनाङ्गीं भजन्मानसाम्भोज शुभ्रान्तभृङ्गीं ज्वलत्कान्तिवह्नीं जगन्मोहनाङ्गीं भजन्मानसाम्भोज भृङ्गीं निजस्तोत्रसङ्गीतनृत्य प्रभाङ्गीं भजे शारदां वामजस्रं मदम्बा निजस्तोत्रसङ्गीतनृत्य प्रभाङ्गीं भजे शारदां वामजस्रं मदम्बा भवां भोजनेत्राजसम्पूजमानां लसन्मन्दहासप्रभावक्त्रचिह्ना भवां भोजनेत्राजसम्पूजमानां लसन्मन्दहासप्रभावक्त्रचिह्ना चल चञ्चला चारुताटङ्ककर्म भजे शारदां वामजस्रं मदम्बा चल चञ्चला